श्रीमहासरस्वती स्तवम्। अश्वतर उवाच जगद्धात्रीमहं देवीमारिराधयिषु शुभां स्तोष्ये प्रणम्य शिरसा ब्रह्मयोनिं सरस्वतीं सदसद्देवि यत्किञ्चित् मोक्षवक्षार्थवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितं त्वमक्षरं परं देवी यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्म विश्वश्चैतक्षरमात्मकं दारुण्यवस्थितो वह्निर्भौमाश्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगच्चेदमशेषतः ओङ्काराक्षरसंस्थानां यत्तु देवी स्थिरा स्थिरं तत्र मात्रातयं सर्वमस्ति यद्देवी नास्ति च त्रयो लोकाश्रयो वेदाश्रयविद्यं पावकत्रयं त्रीणि ज्योतिर्तीषीं वर्णाश्च त्रयो धर्मागमास्तथा त्रयो गुणाश्रयः शब्दश्रयो वेदास्तथा श्रमाः त्रयः कालास्तथावस्थाः पितरोर्हर्निषादयः ये तन्मात्रात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोमसंस्थां हविसंस्थां पाकसंस्थाश्च सप्तयाः तास्वदुच्चारणदेवी क्रियन्ते ब्रह्मवादिभिः अनिर्देशं तथा चान्यदर्थमान्त्रावितं परम् अविकार्यक्षयं दिव्यं परिणामविवर्जितं तवैतत्परं रूपं यन्न शक्यं मयोदितुं न चास्येन न तज्जिह्वा ताम्रोष्टादिभिरुच्यते इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्को ज्योतिरेव च विश्वावासं विश्वरूपं विश्वेश्वं परमेश्वरं साङ्ख्यवेदान्तवादोक्तं बहुशाखास्थिरीकृतम् अनादिमध्यनिधनं सदसन्न सदेव यत् एकान्त्वनेकं नाप्येकं भवभेदसमाश्रितम् आनाख्यं षड्गुणाख्यश्च वर्गाख्यं त्रिगुणाश्रयं नानाशक्तिमतामेकं शक्तिवैभविकं परं सुखासुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवी त्वया व्याप्तं सकलं निष्कलच्च यत् अद्वैतावस्थितं ब्रह्म यच्च द्वैते व्यवस्थितं येऽर्था नित्या ये विनश्यन्ति चान्ये ये वा स्थूला ये च सूक्ष्मातिसूक्ष्माः ये वा भूमौ येऽन्तरिक्षेऽन्तयो वा तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्च मूर्तं समस्तं यद्वा भूतेष्वेकमेकं च किञ्चित् यदिष्यस्तिष्मातले केन्यतो वा तत्सम्बन्धं तत्स्वरैर्यञ्जनैश्च इति श्रीमार्कण्डेयपुराणे त्रयोविंशोऽध्याये अश्वतरप्रोक्त महासरस्वतीस्तवम्।